पुष्पम पेज नंबर 410 देवी सूक्तम श्री गुरुभ्यो नमः हरिः ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः हरिः ॐ ॐ अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भावैर्भर्म्यहमिन्द्राग्नी अहमश्विनो भाम् अहं सोममाहनसं विभर्म्यहं त्वष्टारमुतपूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्मते अहं राष्ट्रे सङ्गमने वसूनां चिकितुषे प्रथमाय यज्ञियानां तां मा देवा व्यदधु पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्ते मया सो अन्नमत्ति यो विपश्यति यः प्राणिति यैः शृणोत्युक्तम् हमन्त वो मान्त उपक्षियन्ति श्रुति श्रुत श्रुद्धिवान्ते वदामि अहमेव स्वयमिदं वदामि युष्टं देवेभिरुतमानुषेभिः यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माणं तमृषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सर्वे हन्तवा अहं जनाय समदं कृणम्यहं द्यावा पृथिवी आविवेश अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्व हन्तः समुद्रे ततो वितिष्ठे भुवनानु विश्वतामुद्यां वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा परयेना पृथिवै तावते महिना संबभूव परो दिवा परयेना पृथिवै तावते महिना संबभूव ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीमद्भगवद्गीता पेज नंबर 70 गदशुद्धि फ्रॉम वर्सेस 32 to 39 पेज नंबर 70 ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीमष्टादशाध्यायिनीम् अम्बत्वा मनसन्दधामि भगवद्गीते भवद्वेषिणे वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दम्
कृष्णं वंदे जगद्गुरुं। श्री भगवानुवाच कालोस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋते पित्वं न भविष्यन्ति सर्वे एव स्थिता प्रत्यनिकेषु योधा तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहता पूर्वमेव निमित्तमात्रं भवसव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यतिष्ठा युद्धस्वजेतासि रणे सपत्नान्। संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटे नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतभीत प्रणम्य। अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत् प्रणश्यत्यनुरज्यते च दक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घा तस्माच्च तेन नमिरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेव पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेत्तासि विद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपं वायुर्यमोऽग्निर्वरुणशशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते वायुर्यमोऽग्निर्वरुणशशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्नन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तगनविदुसुरासुरगणा देवाय तस्मै नमः। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु।